सर्वेभ्यो नमः। अस्मिन् ज्ञानसंवादे समेषां स्वागतं वर्तते। अद्य साहित्यस्य परमतत्त्वस्य रसस्य विषये चर्चां कुर्मः। साहित्यदर्पणे रसस्य स्वरूपं निरूपितं वर्तते। सत्त्वोद्रेकादखण्डस्वप्रकाशानन्दचिन्मयः वेद्यान्तरस्पर्शशून्यो ब्रह्मास्वादसहोदरः लोकोत्तरचमत्कारप्राणः कैश्चित् प्रमातृभिः स्वाकारवदभिन्नत्वेनायमास्वाद्यते रसः। रसः कीदृशः? तर्हि सत्त्वोद्रेकात् अखण्डस्वप्रकाशानन्दचिन्मयः। सत्त्वोद्रेकात् नाम सत्त्वस्य आविर्भावात्। सत्त्वं नाम किं? तर्हि कथितं वर्तते रजस्तमोभ्याम् अस्पृष्टः मनःसत्त्वमिहोच्यते। यस्मिन् रजोगुणस्य तमोगुणस्य च स्पर्शमात्रमपि नास्ति तत् सत्त्वं। तर्हि तस्य उद्रेकात् नाम आविर्भावात्। तस्मात् किम्? अखण्डः। अखण्डः नाम यस्य प्रतीतिः यत्र विभावानुभावव्यभिचारी भावानां समूहालम्बनात्मकप्रतीतिः भवति, तेषां सर्वेषाम् आस्वादनम् एकत्वेन भवति। अखण्डः स्वप्रकाशानन्दः स्वेन प्रकाशः, अर्थात् आत्मना एव सः रसः प्रकाशते। आनन्दचिन्मयः। आनन्दचिन्मयः नाम चिन्मयो नाम ज्ञानं, ज्ञानस्वरूपम्, आनन्दम्, आनन्दस्वरूपम् इति। अखण्डः स्वप्रकाशः आनन्दचिन्मयः इति। वेद्यान्तरस्पर्शशून्यः अर्थात् वेद्यान्तरं नाम अन्यज्ञेयपदार्थस्य सम्पर्कः। वेद्यान्तरस्पर्शः, स्पर्शो नाम सम्पर्कः, तस्य सम्पर्केण रहितः, साकल्येन तस्य सम्पर्केण रहितः ब्रह्मास्वादसहोदरः। ब्रह्मास्वादं नाम ब्रह्मज्ञानं, सहोदरो नाम सदृशं, ब्रह्मज्ञानसदृशोऽयं रसः। ब्रह्मास्वादसहोदरः लोकोत्तरचमत्कारप्राणः। लोकोत्तरो नाम अलौकिकः, अलौकिकः चमत्कारः विस्मयः, अलौकिकविस्मयः प्राणः यस्य, जीवनं यस्य, अलौकिकचमत्कारः जीवनं यस्य तत् सः रसः। अलौकिकचमत्कारप्राणः कैश्चित् प्रमातृभिः। प्रमातृभिः नाम काव्यतत्त्वविद्भिः, काव्यार्थविद्भिः स्वाकारवत्, स्वस्य निजस्य शरीर, आकारो नाम शरीरः, निजशरीरवत् अयं रसः आस्वाद्यते। निजशरीरत्वेन कथं? यथा शरीरे अवयवाः बहवः अवयवाः सन्ति, परन्तु शरीरः एकः एव अवयवी, तथैव काव्येपि बहूनि अङ्गानि सन्ति, परन्तु रसेपि बहूनि अङ्गानि सन्ति, परन्तु सः रसः एकत्वेन, साकल्येन, समूहालम्बनात्मकज्ञानेन अनुभूयते, ज्ञायते, अनुभूयते सः रसः। एतादृशः स्वरूपः रसस्य साहित्यदर्पणकारेण कथितम्। अधुना भवतां कृते प्रश्नः। ब्रह्मास्वादसहोदरः, अत्र आस्वादपदः वाचकः, लक्षकः उत व्यञ्जकः? वाचकश्चेत् वाच्यः कः, लक्षकश्चेत् लक्ष्यः कः, व्यञ्जकश्चेत् व्यङ्ग्यः कः?